ओम श्री गणेशाय नमः। अथ श्री प्रदोष अष्टक स्तोत्रम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलात्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो, वेणुं दधत् पद्मजस्तालो। निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः, सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरवसिद्धसाध्व, विद्याधरामरवराप्सरसां गणश्च। येऽन्ये त्रिलोकनिलया सह भूतवर्गाः, प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने ज्यमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयो नित्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी, तद्दोष परिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे,
येनाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलाससैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पदमजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो नित्ये न दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र
पुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासस्यैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पदमजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातं गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो नित्ये न दानाद्य सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासस्यैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे
वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनवपुर्देवः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो नित्ये न दानाद्य सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलाससैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनवपुर्देवः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया
सहभूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो नित्ये न दानाद्य सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासैव भुवने त्रिजगाज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो नित्ये न दानाद्य सुकर्मभिः। अतो दारिद्र्यमापन्नः
पुत्रस्थे द्विजभामिनी तद्दोष परिहार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो नित्ये न दानाद्यैषु कर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं
समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यमन्यमनसान्ध्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलात्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलाससैव भुवने त्रिजगाज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पदमजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनवपुर्देवाः समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरवसिद्धसाध्व विद्याधरामरवराप्सरसां गणश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरप्रार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाध्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो नित्ये न दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम्।